दशकं 70 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। इति त्वयि रसाकुलं रमितवल्लभे वल्लभात् कदापि पुरमम्बिका कमितुरम्बिका कानने समेत्य भवता समं निशिनिवेश्य दिव्योत्सवं सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमतोल्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तथा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरी। सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनिन् क्वचिदपाहसं तैः मां व्यधुर्वाहसं भवत्पदसमर्पणात् अमलतां गतोऽस्मीत्यसौ सुवन्निजपदं ययौ व्रजपदं च गोपामुधा। कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैर्जहारधनधानुगत् सकिल शङ्खचूडो बलाः अतिधृतमनुधृतस्तमतमुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या ददाः। दिनेषु ससुहृजनैः सह विनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाम् अमृतपारनादायिनी विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः। भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनादतिष्ठते स्म भवते वृषरूपी शाक्वरोत जगदीत्रितिहारी मूर्तिमेष बृहतीं प्रददानः पङ्क्तिमाशु परिगूर्ण्य पशूनां छन्दसां निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्मभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्न मदयः सुरलोकम्। चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्तते च वृषचेतसि भूयान् मोदयेत्यभिनुतोऽसि सुरैस्त्वम्। औक्षकानि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदी इत्थमाततः सीतैः सह गोपैरित्थमाततः सीतैः सह गोपैर्गेहगत्वमववात पुरेश औक्षकानि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदी इत्थमातः सीतैः सह गोपैर्गेहगत्वमववात पुरेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द।